भवति वा? अमरकोशः नाम लिङ्गानुशासनं प्रथमं काण्डं सपातालभोगिवर्गः अधो भुवनपातालं बलिषद्मुरसातलं नागलोकोऽथ कुहरं सुशिरं विवरं विलं छिद्रं निर्व्यसनं लोकं रन्ध्रं शुभ्रं वपाशुषिः कर्तावटोपविश्वभ्रे सुरन्ध्रे सुशिरं त्रिषु अन्धकारो स्त्रियां स्वान्तं तमिस्सन्ति विनं तमः भान्ते गाढेन्द्रतमसं श्रीरामतमसं तमः विश्वक्सन्तमसं नागाः काद्रवेया सरीसुराः शेषोऽनन्तो वासुकिस्तु सर्पराजो दगोनसे कीलित्सस्यादजगरे चयोर्वाहस इत्युभौ अमलगर्दो जलव्यालः समो राजिरतुण्डुभौ मारुधानो मारुलाहिः निर्मुक्तो मुक्तकञ्चुकः सर्पः प्रदाकुर्भुजगः भुजङ्गो हि भुजङ्गमः आशीविष विषधरः चक्रीव्याळः सरीसृपः कुण्डलीगूढपा चक्षुश्रवाः काकोदरः फणिः दर्वीकरो दीर्घपृष्ठः दन्तशूको विलेशयः मृगः पन्नगो भोगी जिह्वगः पवनाशनः हम्म। लेलिहानो गिरसनः गोकर्णः कञ्चुकी तथा कुम्भीनः हरिर्भोगधरस्तथा हरे शरीरं भोगः स्यात् आशीरप्यहितं स्त्रिका दृष्ट्वा हेयं विशास्थ्यादि स्फटायां तु फणाद्वयोः समौ कञ्चुकनिर्मोकौ स्वेदस्तु गरलं विषं पुंसि क्लीवे च काकोलकालकूटहलाहलाः सौराष्ट्रिककुलिकेयः ब्रह्मपुत्रप्रदीपनः दारदो वत्सनाभश्च विषभेद अमीनव विषवैद्यो जाङ्गुलीकः व्याश्यूतितुण्डिकः पुनरेकवारं वदति वा? लेलिहेनो आ, मारुधानो मातुलाहिः न न तत्र अत्र आरभ्य अधोभुवनपातालम् आरभ्य। अस्तु अधो भुवनपातालं बलिसद्मनसातलं नागलोकोऽथ कुहरं सुशिरं विवरं बिलं छिद्रं निर्व्यसनं लोकं अन्धं शुभ्रं वपाशुषि कर्तावटोपविश्वभ्रे सरन्थे सुशिरं त्रिषु अन्धकारो स्त्रियां ध्वान्तं तमिस्रं तिमिरं तमः ध्वान्ते गाढेन्द्रतमसं क्षीणोऽन्धतमसं तमः विश्वक्सन्दमसं नागाः कादवेयाः सरीश्वराः शेषोऽनन्तो वासुकिस्तु सर्पराजो दघोनसे किलित्सस्याधिकारे श्रीर्वाहस इत्यवौ मलगर्दो जलव्यालः समूलाजिलदुण्डुभौ मारुधानो मातुलाहिर्निर्मुक्तो मुक्तकञ्चुकः सर्पः प्रदाकुर्भुजगो भुजङ्गो हिर्भुजङ्गमः नारी विश्वविषधरश्चक्रीव्यालः सरीसृपः कुण्डलीगूढभाषक्षुश्रवाः काकोदरफणिः दर्भीकरो दीर्घपुष्टो दन्तशूको बिलेशयः पुरगः पण्डगो भोगी जिह्वगः पवनाशनः लेलिहानो गिरसनः गोकर्णः कञ्चुकी तथा कुम्भीन च फणधरः करिर्भोगधरस्तदा अहे शरीरं भोगः स्यादाशीरप्यहिदं स्त्रिगा दृष्ट्वा हेयं विषास्त्यादिस्फटायां तु फणाद्वयोः समौ वंशवनिर्मोकौ क्वेणस्तु वरदं विषं पुंसिक्लीबे च काकोलकालकूटहलाहलाः सौराष्ट्रिकसौर्यकेयो ब्रह्मपुत्रः प्रदीपनः नारदो वत्सनाकस्य विषपर्वामीनव विषभेदामीनव विषवैद्यो जाङ्गुलीको यालग्राह्य धुण्डिकः अस्तु। तथा नाट्यस्य च इति श्री अमरसिंहप्रणीते रामलिङ्गानुशासने प्रथमकाण्डे पातालभोगिवर्गः सम्यक्। अस्तु, कथा नास्ति किल? नास्ति चर्या अस्तु, समापयतु। सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः। अस्तु। हम्म? अच्छा आचार्य सोमवासरे कथा सोमवासरे कक्ष्या न भवति। अहं